स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुम् अभ्यागतोर्णम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् अरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्याः ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथीप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसाम् अपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवच्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय
वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वै भूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रञ्च फलञ्चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः फलश्रुतिः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् क्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षम् अवाप्तवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः सर्गः। Special instruction. There are 125 names in this hymn. Since the number 108 is considered important in the tradition of recitation of hymns as also ritualistic worship, some of the commentators of Valmiki's Ramayana tried to give explanations in conformity with this belief. Maheshwara Tirtha regards the portion from the verse 7 beginning with Sarva Devatmakaha up to the verse 21 ending with Loka Sakshine as the real Aditya Hridaya, since there are 108 names in this series. Govindaraja, on the other hand, takes the verses 10 to 21 as Aditya Hridaya, though the number of names is only 81. Be that as it may, for ordinary devotees like us, the entire hymn is holy and hence fit to be recited. The Namavalis that follow now can be used both in worship and in Surya Namaskar. Atha Namavalihi. Om Rashmimate Namaha. Om Samudyate Namaha. Om Devasura Namaskritaya Namaha. Om Vivasvate Namaha. Om Bhaskaraya Namaha. Om Bhuvaneshwaraya Namaha. Om Sarvadevatmakaya Namaha.
ॐ तेजस्विने नमः। ॐ रश्मिभावनाय नमः। ॐ देवासुरगणलोकपालाय नमः। ॐ ब्रह्मणे नमः। ॐ विष्णवे नमः। ॐ शिवाय नमः। ॐ स्कन्दाय नमः। ॐ प्रजापतये नमः। ॐ महेन्द्राय नमः। ॐ धनदाय नमः। ॐ कालाय नमः। ॐ यमाय नमः। ॐ सोमाय नमः। ॐ अपांपतये नमः। ॐ पितृदेवतायै नमः। ॐ वसुमूर्तये नमः। ॐ साध्यमूर्तये नमः। ॐ अश्विनीमूर्तये नमः। ॐ मरुन्मूर्तये नमः। ॐ मनवे नमः। ॐ वायवे नमः। ॐ वह्नये नमः। ॐ प्रजारूपाय नमः। ॐ प्राणाय नमः। ॐ ऋतुकर्त्रे नमः। ॐ प्रभाकराय नमः। ॐ आदित्याय नमः। ॐ सवित्रे नमः। ॐ सूर्याय नमः। ॐ खगाय नमः। ॐ पूष्णे नमः। ॐ गभस्तिमते नमः। ॐ सुवर्णसदृशाय नमः। ॐ भानवे नमः। ॐ स्वर्णरेतसे नमः। ॐ दिवाकराय नमः। ॐ हरिदश्वाय नमः। ॐ सहस्रार्चिषे नमः। ॐ सप्तसप्तये नमः। ॐ मरीचिमते नमः। ॐ तिमिरोन्मथनाय नमः। ॐ शम्भवे नमः। ॐ त्वष्ट्रे नमः। ॐ मार्तण्डकाय नमः। ॐ अंशुमते नमः। ॐ हिरण्यगर्भाय नमः। ॐ शिशिराय नमः। ॐ तपनाय नमः। ॐ भास्कराय नमः। ॐ रवये नमः। ॐ अग्निगर्भाय नमः। ॐ अदितेः पुत्राय नमः। ॐ शङ्खाय नमः। ॐ शिशिरनाशनाय नमः। ॐ व्योमनाथाय नमः। ॐ तमोभेदिने नमः। ॐ ऋग्यजुस्सामपारगाय नमः। ॐ घनवृष्टये नमः। ॐ अपांमित्राय नमः। ॐ विन्ध्यवीथीप्लवङ्गमाय नमः। ॐ आतपिने नमः। ॐ मण्डलिने नमः। ॐ मृत्यवे नमः। ॐ पिङ्गलाय नमः। ॐ सर्वतापनाय नमः। ॐ कवये नमः। ॐ विश्वस्मै नमः। ॐ महातेजसे नमः। ॐ रक्ताय नमः। ॐ सर्वभवोद्भवाय नमः। ॐ
नक्षत्रग्रहताराणाम् अधिपाय नमः। ॐ विश्वभावनाय नमः। ॐ तेजसामपि तेजस्विने नमः। ॐ द्वादशात्मने नमः। ॐ पूर्वाय गिरये नमः। ॐ पश्चिमायाद्रये नमः। ॐ ज्योतिर्गणानां पतये नमः। ॐ दिनाधिपतये नमः। ॐ जयाय नमः। ॐ जयभद्राय नमः। ॐ हर्यश्वाय नमः। ॐ सहस्रांशवे नमः। ॐ आदित्याय नमः। ॐ उग्राय नमः। ॐ वीराय नमः। ॐ सारंगाय नमः। ॐ पद्मप्रबोधाय नमः। ॐ मार्ताण्डाय नमः। ॐ ब्रह्मेशानाच्युतेशाय नमः। ॐ सूर्याय नमः। ॐ आदित्यवर्चसे नमः। ॐ भास्वते नमः। ॐ सर्वभक्षाय नमः। ॐ रौद्राय वपुषे नमः। ॐ तमोघ्नाय नमः। ॐ हिमघ्नाय नमः। ॐ शत्रुघ्नाय नमः। ॐ अमितात्मने नमः। ॐ कृतघ्नघ्नाय नमः। ॐ देवाय नमः। ॐ ज्योतिषां पतये नमः। ॐ तप्तचामीकराभाय नमः। ॐ वह्नये नमः। ॐ विश्वकर्मणे नमः। ॐ तमोभिनिघ्नाय नमः। ॐ रवये नमः। ॐ लोकसाक्षिणे नमः। ॐ भूतनाशनाय नमः। ॐ भूतस्रष्टे नमः। ॐ प्रभवे नमः। ॐ पायते नमः। ॐ तपते नमः। ॐ वर्षते नमः। ॐ सुप्तेषु जाग्रते नमः। ॐ भूतेषु परिनिष्ठिताय नमः। ॐ अग्निहोत्राय नमः। ॐ अग्निहोत्रिणां फलदायकाय नमः। ॐ परमसमर्थाय भगवते ब्रह्मणे नमः। नवग्रहस्तोत्रम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संशयः व्यासो ब्रूतेन संशयः व्यासो ब्रूतेन संशयः इति व्यासविरचित नवग्रहस्तोत्रं सम्पूर्णम्।